पञ्चदशाधिकशततमः सर्गः। नन्दिग्रामनिवासः। ततो निक्षिप्य मातृः स अयोध्यायां दृढव्रतः। भरतः शोकसन्तप्तो गुरूनिदमथाब्रवीत्। नन्दिग्रामं गमिष्यामि सर्वानामन्त्रयेद्यवः। तत्र दुःखमिदं सर्वं सहिष्ये राघवं विना। गतश्च हि दिवं राजा वनस्थस्य गुरुर्मम। रामं प्रतीक्षे राज्याय स हि राजा महायशाः। एतच्छ्रुत्वा शुभं वाक्यं भरतस्य महात्मनः। अब्रुवन्मन्त्रिणः सर्वे वसिष्ठश्च पुरोहितः। सदृशं श्लाघनीयं च यदुक्तं भरतं त्वया। वचनं भ्रातृवात्सल्यादनुरूपं तवैव तत्। नित्यं ते बन्धुलुप्तस्य तिष्ठतो भ्रातृसौहृदे। आर्यमार्गं प्रपन्नस्य नानुमन्येत कः पुमान्। मन्त्रिणां वचनं श्रुत्वा यथाभिलषितं प्रियम्। अब्रवीत्सारथिं वाक्यं रथो मे युज्यतामिति। प्रहृष्टवदनः सर्वा मातृः समभिवाद्यतः। आरुरोह श्रीमान् शत्रुघ्नेन समन्वितः। आरुह्य च रथं शीघ्रं शत्रुघ्नपरतावुभौ। ययतुः परमप्रीतो वृत्तो मन्त्रपुरोहितैः। अग्रते गुरवस्तत्र वसिष्ठप्रमुखा द्विजाः। प्रययोः प्रान्मुखाः सर्वे नन्दिग्रामो यतोऽभवत्। बलं च तदनाहूतं गजाश्वरथसङ्कुलं। प्रययो भरते याते सर्वे च पुरवासिनः। रतस्थः स हि धर्मात्मा भरतो भ्रातृवत्सलः। नन्दिग्रामं ययो तूर्णं शिरस्याधाय पादुके। ततस्तु भरतं क्षिप्रं नन्दिग्रामं प्रविश्य सः। अवतीर्य रथात् तूर्णं गुरूनिदमुवाचः। एतद्राज्यं मम भ्रात्रा दत्तं सन्न्यासवत् स्वयं। योगक्षेमवहेतस्य पादुके हेमभूषिते। भरतः शिरसा कृत्वा सन्न्यासं पादुके ततः। अब्रवीद्दुःखसन्तप्तः सर्वं प्रकृतिमण्डलं। छत्रं धारयेत् क्षिप्रम् आर्यपादविमौ मतौ। आभ्यां राज्ये स्थितो धर्मः पादुकाभ्यां गुरोर्मम। भ्रात्रा हि मयि सन्न्यासो निक्षिप्तः सौहृदादयम्। तमिमं पालयिष्यामि राघवागमनं प्रति। क्षिप्रं संयोजयित्वा तु राघवस्य पुनः स्वयं। चरणौ तौ तु रामस्य द्रक्ष्यामि सह पादुकौ। ततो निक्षिप्तभारोऽहं राघवेण समागतः। निवेद्य गुरवे राज्यं भजिष्ये गुरुवर्तिताम्। राघवाय च सन्न्यासं दत्वे मे वरपादुके। राज्यं चेदमयोध्यां च धूतपापो भयावहम्। अभिषिक्ते तु काकुत्स्थे प्रहृष्टमुदिते जने। प्रीतिर्मम यशश्चैव भवेद्राज्याच्चतुर्गुणम्। एवं तु विलपन् दीनो भरतः स महायशाः। नन्दिग्रामे करोद्राज्यं दुःखितो मन्त्रिभिः सह। सवल्कलजटाधारी मुनिवेशधरः प्रभुः। नन्दिग्रामे वसद्वीरः ससैन्यो भरतस्तदा। रामागमनमाकाङ्क्षन् भरतो भ्रातृवत्सलः। भ्रातुर्वचनकारी च प्रतिज्ञापारगस्तथा। पादुके त्वमभिषिच्याथ नन्दिग्रामे वसत्तदा। सबालव्यजनं छत्रं धारयामास स स्वयं। भरतशासनं सर्वं पादुकाभ्यान्नवेदयत्। ततस्तु भरतः श्रीमान् अभिषिच्यार्यपादुके। तदधीनस्तदा राज्यं कारयामास सर्वदा। यदा हि यत्कार्यमुपैति किञ्चिदुपयानं चोपहृतं महार्हं। स पादुकाभ्यां प्रथमं निवेद्य चकार पश्चाद्भरतो यथावत्। इत्यार्षे श्रीमद्रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् अयोध्याकाण्डे नन्दिग्रामनिवासो नाम पञ्चदशाधिकशततमः सर्गः। जानकीकान्तस्मरणं जय जय राम राम।